अथ तृतीयो मन्त्रः असुर्यानामते लोका अन्धनतमसावृताः तागस्से प्रेत्याभिगच्छन्ति ये गेजात्महनो जनाः। स्थूलरूपेण मन्त्रार्थस्तु अवगतः एव। पूर्वं यदभिहितम् उपासनं सर्वत्र ब्रह्मात्मकत्वानुसन्धानरूपं वासुदेवमयत्वेन रूपेण जगतः परिपूर्णस्य अवलोकनरूपं तादृश्यां विद्यायां शीघ्रप्रवृत्त्यर्थम् उपपादयति। ये परम् आत्महनः जनाः ते रौरवादिनरकं गच्छन्ति। आत्महनः जनः इति चेत् आत्मघातिनो जनाः इत्यर्थः। आत्मघातिनो जनाः इति चेत् परमपुरुषमेव सर्वत्र आत्मत्वेन रूपेण अनुसन्धानं कर्तुं ये परं सन्नद्धाः न वर्तन्ते तादृशं च अनुसन्धानं कर्तुं न पारयन्ति ते इहैव परमपुरुषम् अनुसन्धातुं न सिद्धाः इति ते स्वतः एव आत्मघातिनः। परमपुरुषेण परमया कृपया जीवात्मने इदं पाञ्चभौतिकं देहं तु भगवदाराधननिमित्तञ्च अनुगृहीतम्। आत्मत्वानुसन्धानार्थम् अनुगृहीतम्। एतन्विना अन्यः मार्गः नास्ति इत्यपि पूर्वमेव प्रोक्तम्। किञ्च विद्यायां कर्माङ्गत्वञ्च अनिवार्यं। कर्माङ्गक आत्मत्वानुसन्धानविद्यया एव एषः मोक्षम् अधिगन्तुं शक्नोति इति च अभिहितम्। अतः ये परम् एतादृशम् अनुसन्धानं कर्तुं न प्रभवन्ति ते स्वतः आत्मघातिनः भवन्ति। तेषां कृते अन्धलोकावाप्तिः एव रौरवादिनरकावाप्तिः एव। अतः शीघ्रमेव अस्मिन्नेव जन्मनि इदानीमेव परमपुरुष अनुसन्धानविषये त्वरां कुर्वन्तु इत्येतदर्थमुपपादयति। वक्ष्यमाणविद्यायां शीघ्रं प्रवृत्त्यर्थम् आत्मत्वानुसन्धानरूप परमपुरुषस्य सर्वावास्यत्वरूपाय विद्या वर्तते। अग्रे वक्ष्यमाणापि या विद्या तस्यां विद्यायां शीघ्रप्रवृत्तिः भवेत्, त्वरया प्रवृत्तिः भवेत्। उक्तप्रवकारकब्रह्मवेदनविधुरतया विद्येषणायोगाच्च अन्यथा भवद्भिः ज्ञानानुष्ठानैः आत्मघातिनां निरयपातः अवश्यं भावीत्याह। उक्तप्रकारब्रह्मवेदनविधुरया यदि च ब्रह्मवेदनविधुरता, ब्रह्मवेदन अभावः, ब्रह्मोपासन अभावः, ब्रह्मोपासनं कर्तुं न प्रभवन्ति इत्यर्थः। कथम् उक्तप्रकारेण ईशावास्यम् इत्याद्युक्तरीत्या तदानीं
एवं रूपेण उपासनं न करोति तर्हि केवलं लौकिक विषयेष्वेव व्याप्तः भवति। केषु? वित्तेषणादिषु। वित्तं नाम धनं, तत्र इषणा इच्छा दो प्रवृत्तिः। वित्तेषणा लोकेषणा पुत्रेषणा इत्येवं रूपेण इषणाद्त्रयं तादृशेषु इत्यतः उपलक्षणविधया सर्वं ग्राह्यम्। तादृशेष्वेव नाम लौकिकेषु विषयेष्वेव प्रवृत्तः भवति, तदर्थमेव इदं समुपलब्धम् इत्येवं रूपेण मन्यमानः तत्रैव प्रवृत्तः भवति चेत् तदानीं तत्कृते पूर्णरूपेण निरयपातः एव। अन्यथा भवद्भिः ज्ञानानुष्ठानैः आत्मघातिनां निरयपातः अवश्यं भावी। अनुष्ठानं तु ज्ञानानुष्ठानम्, परन्तु पूर्णरूपेण प्रवृत्तिर्नास्ति, उक्तरीत्या आत्मत्वानुसन्धानं कर्तुं न प्रभवति। अतः सः तत्कृते निरयपादः एव। अतः उक्तरीत्या अथवा वक्ष्यमाणपद्धत्या परमपुरुषस्य अनुसन्धानम् अनिवार्यमेव, नाम उपासनम् अनिवार्यमेव। कदाचित् ज्ञानमेव अनुष्ठीयते, कदाचित् केवलं कर्म, तदुभयमपि न हि गुणाय कल्पते प्रत्युत दोषाय कल्पते। अतः तदुभयमपि समेत्य भवेत् तादृश्या वक्ष्यमाणया पद्धत्या परमपुरुषस्य अनुसन्धानम् उपासनम् अनिवार्यम्। अन्यथा निरयपातः इत्येनाम नरकप्राप्तिः अवश्यं भावि भवत्येव इत्याह। असुर्या नाम ते लोका इति असुर्याः असुरस्य स्वम् इति पाणिनीयसूत्रानुगुणं सिद्धम् इदं पदम्। असुरस्य स्वम् असुर्यम्, असुरस्य इदम् इत्याकारके अर्थे आसुरं लोकम् इत्यर्थः। असुरसम्बन्धिलोकः, असुरसम्बन्धिलोकः नरकलोकः इति यत् आसुरप्रकृतिका प्रकृतीनाम् अनुभाव्याः आसुरप्रकृतिभिः एव प्राप्याः इत्यर्थः, तादृशः लोकः इत्यर्थः नाम इति प्रसिद्धौ। असुर्यं लोकः, आसुर्यं लोकः, असुरसम्बन्धिलोकः इत्येवं रूपेण तु प्रसिद्धः एव खलु। रौरवादिनरकलोकः इत्यर्थः, प्रसिद्धः प्रसिद्धत्वेन रूपेण नामशब्दः इत्यर्थः। ते नरकसंज्ञिता भीषणतमाः लोकाः सन्ति। ते इति चेत् असुर्या नाम असुर्याः इत्येवं रूपेण नरकसंज्ञिताः भीषणाः अतिभीषणाः लोकाः सन्ति इत्यर्थः। तान् तादृशान् लोकान् विशिनष्टि प्रविष्टो भवति इत्यर्थः। कथम्? अन्धेन तमसावृताः, गाढेन अन्धकारेण व्याप्ताः ते लोकाः। ते लोकाः पूर्णरूपेण तमसा व्याप्ताः, तत्र प्रकाशः नास्ति इत्यर्थः। नाम मार्गो नास्ति, मार्गान्तरमेव न भवति, तादृशरूपेण विद्यमानः सः लोकः, तत्र अन्धतमसो लोकः इत्यर्थः। गाढेन नाम शीघ्रं सः अन्धकारः निवारितमेव न भवति, तादृशरूपेण विद्यमानः सः लोकः। ते लोकाः अन्धकारेण व्याप्ताः तमसावृताः लोकाः, तान् लोकान् आलोकप्रसङ्गरहितान् लोकान्, गाढेन अन्धकारेण वर्तते इति चेत् आलोकस्य सम्बन्धः एव नास्ति इत्यर्थः, नाम प्रकाशसम्बन्धः एव नास्ति। प्रकाशप्रसङ्गरहितान् तान् लोकान् ते आत्मघातिनः प्रेत्य प्राप्य इत्यर्थः। तदातन देहात् उत्क्रम्य, नाम इदानीं यः देहः प्राप्तः तं देहं परित्यज्य ते नरकलोकं प्राप्नुवन्ति इत्यर्थः। अभिगच्छन्ति, गच्छन्ति, अभितः गच्छन्ति, परिपूर्णरूपेण गच्छन्ति, निरन्तरमपि गच्छन्ति इत्यर्थः। नाम तादृशलोकावाप्ते सन्ततेः परिहारः एव नास्ति, तादृशरूपेण भवति इत्यर्थः। कार्त्स्न्येन निरन्तरं क्रमशः ते प्राप्नुवन्ति। के? ये के च
देवजातीयाः भवा भवतु एकेचते देवजातीयाः मनुष्यजातीयाः वा भवतु ते सर्वे अपि इत्यर्थः देवजातीयाः मनुष्यजातीयाः मनुष्यजातीयानां मध्ये अपि ब्राह्मणादयः ये सर्वेपि ब्राह्मणक्षत्रियादयो क्षत्रियादयो वा ये केचन वर्तन्ते ते सर्वे इत्यर्थः अत्र तिर्यक्प्राविणप्राणिनां ग्रहणो नास्ति तेषां कृते उपासने एव अधिकारो नास्ति खलु अतः ताते या ये परम् आत्मघातिनः ते सर्वेपि आत्महनः इत्यर्थः आत्महनः इति चेत् आत्मघातिनः इत्यर्थः विद्यते वर्तन्ते वर्तन्ते चेदपि अवर्तन्त इव केचन सन्ति परन्तु न सन्ति इव इदानीं वयं यदि एतादृशेन भगवता भाग्यवशात् समुपादत्तेन अनेन शरीरेण पाञ्चभौतिकेन परमपुरुषस्य उपासनं न कुर्मः तर्हि इदं योग्यं शरीरम् अवाप्य अपि अनवाप्यमिव इत्यर्थः तदर्थं श्रुतिवाक्यमपि उद्धरते तत्र असन्नेव स भवति असद्ब्रह्मेति वेद चेत् यदि ब्रह्म परमपुरुषः आत्मत्वेन रूपेण अस्मिन् प्रपञ्चे पूर्णरूपेण व्याप्य वर्तते इत्येतत् न गृह्णाति नावगच्छति तर्हि सः असन्नेव भवति सः स्वतः अस्मिन् लोके अविद्यमान इव भवति इत्यर्थः नाम नास्तिकाः सर्वेपि नास्तिकसदृशाः एव भवन्ति नाम न सन्ति इव एव इत्येव भवन्ति इत्यर्थः कदाचिदपि तेषां कीर्तिर्वा तेषां स्थितिर्वा किमपि अजरामरणं पूर्णरूपेण निरन्तरं स्थिरमेव न भवति इत्यर्थः ये परं सन्तः सति अस्ति इत्येवं रूपेण वदन्तः एव इमं देहं परित्यज्य अगच्छन् ते इदानीमत्र न सन्ति पाञ्चभौतिकेन देहेन तथापि सन्ति इत्येव भावः वर्तते खलु तथा इत्यर्थः असन्नेव स भवति असत्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेत् वेद सन्तमेनं ततो विदुः तदनन्तरं सः इदानीमपि अत्र अस्माभिः सहैव वर्तते अस्माभिः सहैव वर्तते इति तदीयम् अस्तित्वमेव पूर्णरूपेण अनुभवन्तः एते लोकाः भवन्ति इत्यर्थः अतः असद्ब्रह्मेति वेद चेत् असन्नेव भवति इत्याम्नाताम् असत्कल्पतां स्वात्मानं नयन्तः स्वस्य स्वतः असत्त्वमेव भावयति इत्यर्थः नाम स्वस्य सत्त्वं कथमपि स्थिरमेव न भवति इत्यर्थः नाम इतः गमनानन्तरं सः असन्नेव भवति इत्यर्थः देहपादमुखेन पातकवर्गोपलक्षणमिदम् देहपात अनन्तरम् एषः आत्मघाती भवति इति चेत् आत्मघाती भवति तर्हि नरकं प्राप्नोति इत्यर्थः अतः पातकवर्गम् एषः पातकादिकम् अकरोत् अतः तदनुगुणम् एषः असन्नेव भवति इत्यर्थः इति जनाः जनिमन्तः संसरन्तः आत्महनो जनाः इत्यर्थः जनाः के जनिमन्तः केवलम् उत्पत्तिमन्तः इमे तादृशाः इमे केवलम् आत्मघातिनः इत्यर्थः संसरन्तः एव भवन्ति अस्मिन् लोके इत्यर्थः इति इत्येवं रूपेण सरलरूपेणस्य भाष्यं परिपूर्तं वेदान्ताचार्यैः ततश्च अत्र सुबोधिनि तदपि सङ्ग्रहरूपेणैव वर्तते तथापि आलोपयामः विद्यायाम् अविलम्बेन प्रवर्तये अविदुषाम् अनर्थमाः विद्यायाम् अविलम्बेन प्रवृत्तिः विलम्बः एव न भवेत् झटिति प्रवृत्तिर्भवेत् ज्ञातं चेत् प्रवृत्तं भवेत् अहं वारं वारं सर्वेषां कृते कथयामि यदा यद्वस्तु योग्यम् इत्येवं रूपेण यस्मिन् दिने गृहीतं तस्मात् क्षणादारभ्य तदनन्तरक्षणादारभ्य तद् अस्माकीने जीवने अङ्गरूपेण भवेत् योग्यं खलु तत्र विरोधो नास्ति अतः युक्तियुक्तं वचोग्राह्यं बालादपि शुकादपि यद्योग्यं तद् यस्मात् कस्माच्चिदागतं स्यात् तदुपादेयं तदनुवर्तनीयं तादृशमनुसन्धानम् अस्माकं जीवने भवेत् अनुसन्धाने भवेत् परिपूर्णरूपेण अस्माकं प्रवृत्तौ तत् प्रकाशितं भवेत् तदानीमेव तस्य योग्यक्रमः भवति इत्यर्थः
अतः एवं रूपेण इदानीं परमपुरुषस्य आत्मत्वानुसन्धानम् इत्याकारकम् ईशावास्यम् इत्याद्युक्तरीत्या अग्रे च वक्ष्यमाणया पद्धत्या अनुसन्धानं कर्तव्यमिति चेत् आरब्धव्यम् इदानीमेव, विलम्बः न भवेत् इत्यर्थः। झटिति प्रवृत्तिर्भवेत्, अविलम्बेन प्रवृत्तये। किमर्थम् अविलम्बेन प्रवृत्तिः इति चेत् विलम्बेन ये प्रवृत्ताः भवन्ति ते अविदुषः, अविद्वांसः, ये न जानन्ति परमपुरुषस्य उपासनक्रमं, न जानन्ति, न कुर्वन्ति, तेषां कृते अनर्थमेव। अतः अविदुषाम् अनर्थमाः ये परम् एतादृशं तत्त्वम् अजानन्तः एव इदं लोकं परित्यज्य निर्गच्छन्ति ते नरकलोकमेव प्राप्नुवन्ति। सौभाग्यवशात् प्राप्तः एषः पाञ्चभौतिकः देहः ब्राह्मणादि वर्णान्तर्गतत्वेन रूपेण उपासनादि परिज्ञानं विवेकादिकं परिपूर्णरूपेण तावदेव न ब्रह्मविद्यायाम् उपनिषद् रहस्यानाञ्च अधिगन्तुं काचन योग्यतापि परमपुरुषेण प्रदत्ता, तदानीमपि विज्ञाय वयं तत्र न प्रवर्तामहे, तर्हि अस्मत्कृते निरयपातः सहजरूपेण भवत्येव, तत्र सन्देहः एव नास्ति। अतः वक्ति असुर्यानाम ते लोकाः इति। असुरस् यदा असुराः तव प्रकृतयः तेषाम् उपभोगार्थाः असुर्याः, असुराः तव प्रकृतयः राक्षसाः, तेषां प्रकृतिः एव तमः। एते सात्विकानां शुद्धानां परमपुरुष उपासकानां सत्त्वं प्रकृतिः, असुराणां राक्षसानां तमः प्रकृतिः। तव प्रकृतीनां एतेषाम् असुराणाम् उपभोगार्थमेव विद्यमानः लोकः नरकलोकः, सात्विकानाम् उपभोगार्थं विद्यमानः लोकः सः परमपुरुषलोकः इत्यर्थः। अत एतादृशम् उपभोगार्थं विद्यमानान् इमान् असुर्यान् एव लोकान् प्राप्नुवन्ति इत्यर्थः। नाम इति प्रसिद्धौ एते लोकाः असुर्याः अतिभीषणाः इति तु प्रसिद्धाः एव, रौरवादयः नरकाः, तत्रापि स्वामिनारायणसम्प्रदाये तत्र नरकदर्शनं इत्येवं रूपेण एकं किमपि यमदण्डप्रकरणमस्ति खलु, तस्य पूर्णरूपेण उपपादनादिकं कथावार्तादिषु चित्ररूपेणापि तत्र तत्र उपपादनं, तत् ग्रन्थस्यापि तदा तदा अवलोकनार्थं हरिभक्तानां कृते प्रदानं। नाम परमभीतिः समुत्पन्ना भवति चेदेव धर्मे रताः भवन्ति, अतः धर्मभीतिः भवेदिति वदन्ति खलु। धर्मभीतिर्नास्ति चेत् अधर्माचरणात् निवृत्ताः न भवन्ति। धर्मभीतिः इति चेत् कोऽर्थः, धर्मे मार्गे प्रवृत्ताः यदि भवामः तदानीमेव अस्मत्कृते योग्यः योग्यं मार्गदर्शनं भवति, योग्यं स्थानं प्राप्नुमः इत्येवं रूपेण भावः भवेत्। तदर्थं यमदण्डादीनां दर्शनं, तदर्थं निरयादीनां एतेषां नरकलोकानां विषये परिचिन्तनम् अनिवार्यम् इत्यर्थः। यथा हेत्वाभासस्य परिज्ञानम् अपेक्षितं तथा इत्यर्थः। अन्धेन तपसावृताः गाढान्धकार आविष्टाः लोकाः, अन्धतमसा आवृतः, अन्धं तमः नाम अन्धकारविशिष्टं तमः। सा अन्धकारः कीदृशः? गाढान्धकारः। सः गाढान्धकारेण यः लोकः आवृतः, तादृशः अयं लोकः नरकलोकः। ते प्रेत्य मृत्वा तान् लोकान् अभिगच्छन्ति। असुर्याः ते मृत्वा मरणानन्तरम् इहलोकात् गमनानन्तरम् पाञ्चभौतिकमिदं देहं परित्यज्य यदा इतः निर्गच्छन्ति तदानीं तान् लोकान् प्राप्नुवन्ति, गौरवादि नरकलोकान् प्राप्नुवन्ति। के ते?
क्या प्राप्त होती जनाः सामान्याः जनाः आत्महनः जनाः आत्मनः अहनः आत्मज्ञान विधुराः इत्यर्थः नाम ब्रह्मज्ञान विधुराः ब्रह्मज्ञान रहिताः जनाः आत्महनः जनाः आत्मानं अवसादयन्ति संसारकांतारे ततः ब्रह्मज्ञान विधुराः आत्महनः आत्मानं हन्ति इति आत्महनः आत्मानं हन्ति कथम् इति चेत् आत्मानं नाशयन्ति इत्यर्थः आत्मानं नाशयन्ति चेत् आत्मानं अवसादयन्ति आत्मनः अवसादः भवति विनाशः भवति व्यर्थस्थितिः भवति इत्यर्थः परब्रह्मज्ञानमेव नास्ति चेत् आत्मनः उपस्थितिरेव व्यर्था खलु अतः परब्रह्मज्ञानविधुराः आत्मः नो जनाः सम्यक् आत्मानम् अवसादयन्ति आत्मज्ञानं नास्ति चेत् किं भवति कथं हननं भवति अवसादः भवति परमपुरुष परब्रह्मज्ञानं नास्ति चेत् एषः जीवः एतस्मिन् संसारकान्तारे वने एव अतिगाढे संसारे वने भवलोके एव परिपूर्णरूपेण निगूहितः भवति अत्रैव परिभ्रमति विषयलोके एव परिभ्रमति अतः नष्टो भवति यदा च एषः जीवः विषयभोगाद्यासक्तः एव स्वीयं जीवनं परिपूर्णं यापयति तर्हि नष्टप्रायः एव खलु एषः अतः वक्त्यर्थ आत्महनः भवति एषः ब्रह्मज्ञानविधुलः ब्रह्मज्ञानं वर्तते चेत् आत्मानम् अवसादितुम् अवकाशं न यच्छति परं ब्रह्मज्ञानं पूर्णपुरुषोत्तमज्ञानं गुजराती इति मा बोलवो होय तो महाराजना राजीपोमा आवी गया एमना खोड़ामा आवी गया होय तदनन्तरम् एषः आत्मानं न अवसादयति भगवच्छरणवरणे समागतः ततश्च धीरः भवति लोके धिया रममाणः भवति बुद्धिमान् भवति साक्षात् परमपुरुषम् अवाप्तुं यद्यदुपाय समुदायादिकं वर्तते जातम् उपायजातं वर्तते तत्सर्वमनुष्ठाय कथमपि अग्रे सरति आत्मानम् अवसादितुम् अवकाशं न प्रयच्छति अतः इदानीम् एतत् जाग्रद्वचनं ब्रह्मज्ञानविधुरः भवति चेत् आत्मानम् अवसादयति अतः ब्रह्मज्ञानी भव एतद्विना अन्यः मार्गः नास्ति ब्रह्मज्ञानविधुराः ब्रह्मज्ञान विदुरः भवति चेत् संसारकान्तारे आत्मानम् अवसादयति ततः ब्रह्मज्ञानविधुराः आत्महनः इति उच्यन्ते आत्मघातिनः इत्युच्यन्ते ब्रह्मज्ञानविधुराः अत एव हेतो कथम् परमपुरुषं नास्ति नास्ति इति कथयन् परमपुरुषशरणे नायाति परमपुरुषं तं परमात्मानम् अवगन्तुं प्रयत्नमपि न करोति मन्दिरादिषु अत्र तत्र अन्यत्र विराजमानं शिरम् उत्थम्यापि न पश्यति न पश्यति नालोकयति
சர்வதா நாஸ்திகஹ நாஸ்தி நாஸ்தி இதி கதையன்னு அசன்னேவ பவதி சஹ நாம அசப்ராயோ பவதி இத்யர்த்தஹ நாமாபி நஷ்ரூயதே ஆய கய கே கியே குச் கியே குச் மாலும் நஹீ தா ஏவம் ஆத்மானம் அவசாதயதி அத அசன்னேவ சபவதி அசத் பிரம்மேதி வேதசே பிரம்ம அசத் அவித்யமானம் நாஸ்தி இதி ஞாத்வா சஹஸ்வயம் அசன்பவதி இத்யர்த்தஹ அவித்யமான பிராயஹ பவதி இத்யர்த்தஹ நனு பிரம்ம ஜான வைதுர்யே மா பூத அபவர்க்கஹ ஸ்யாத்து சுகிருத சாத்யே லோகஹ தத் கதமுச்யதே நரகாம் ப்ராப்னுவந்தி இதி தத்ராஹ ஜனாஹ ஆத்மஹனோ ஹி ஜனாஹ ஜனிமந்தஹ ப்ரஹ்மஜான விதுரஹ ப்ரஹ்மஜானம் நாஸ்தி தர்ஹி அபவர்கஹ ந பவதி மோக்ஷஹ ந பவதி ब्रह्मज्ञान विदुरः चेत् मोक्षो मास्तु नाम सुकृतलोकः अस्ति खलु स्वर्गादिः तद्भवतु तत्किमर्थं निगयं प्राप्नोति नरकं प्राप्नोति इति कथनं गाढान्धतमसं प्राप्नोति इति तमोलोकं प्राप्नोति इति किमर्थं वक्तव्यं सुकृतसाध्यं लोकं प्राप्नोति स्वर्गादिकम् इति किमर्थं न स्यात् तत् कथमिति उच्यते நரகான் பிராப்னுவந்தி இதி தத்ராஹாம் ஏபரம் ஏதஸ்மின் ஜென்மனே பிரம்மஜான விதுராஹ பவந்தி தே அபவர்க்கம் ந பிராப்னுவந்தி நாம நரகானேவ பிராப்னுவந்தி கிமர்த்தம் நரக பிராப்தி தானீமேவ பவதி யதா ச ஆத்மகாதஹ கிருதஹ காதஹ கிருதஹ நாசஹ கிருதஹ அந்யஸ்ய கஸ்யாபி நாசோ பவதி சேத் நரக பிராப்திரேவ கலு ப்ரஹ்ம ஹத்யா பவதி சேத் சிசு ஹத்யா பவதி சேத் ஸ்திரீ ஹத்யா பவதி சேத் அத்த ஏதத் த்ரயமபி ந ஆத்ம ஹத்யா ஏதே ப்ரஹ்ம ஜ்ஞானம் நாஸ்தி இதி கிருத்வா சுகிருதாதி அந்யஹ ஸ்வர்காதி லோகஹ பவது காமம் கிமர்த்தம் நரக லோகஹ இதி சேத் ப்ரஹ்ம ஜ்ஞானம் நாஸ்தி சேத் ஏஷஹ ஸ்வதஹ ஆத்மகாதி ஆத்மகாதி சேத் நிரீஹ ஏவ லோகஹ நது ஸ்வர்காதி லோகஹ பவதி ஸ்வர்காதி லோகார்த்தம் அனுஷ்டிதம் அபி அக்னிஹோத்ராதிகம் வ்யர்த்தாய கல்பதே அதஹ வக்தி அத்ர ஸ்பஷ்டம் வச்சனம் நரகம் பிராப்னுவந்தி இதி கதம் வதந்தி இதி சேத் ஜனாஹ ஏகே ச ஆத்மஹனோ ஜனாஹ ஆத்மஹனோ ஹி ஜனஹ ஜனாஹ ஜனிமந்தஹ ஜனிமந்தஹ இமே லோகாஹ ஆத்மஹனஹ ஆத்மகாதினஹ இத்யர்த்தஹ யதா கதாசித் ஏஷணா வேகேன ஞானானுஷ்டான வைகல்ய சம்பவேன நரகான் அபிகச்சந்தி இதி யாவத் சம்சாரிணஹ பவந்தி சேத் பரமபுருஷம் தம் பரமாத்மானம் வியாப்ய ந ஆலோகயந்தி சேத் யத்யபி ஸ்வர்காதி லோகாதிகம் பவிதும் அர்ஹதி ததாபி தோஷஹ தாதுஷஹ பவதி சேத் பவேதேவ கலு நரகாதிகம் தத் கதம் பவதி சேத் ஏஷணா வேகேன ஏஷணாயாம் வேகஹ பவதி பித்தேஷணா புத்ரேஷணா லோகேஷணாயாம் வேகஹ பவதி ஆவேகஹ ஆகச்சதி ந
नास्ति अनुष्ठान निरतः एषः यज्ञे आगादिषु वर्तते तथापि एषणा नास्ति परन्तु कथमपि काचन एषणा वेगेन समायाति तो तस्य फलं तु भोक्तव्यमेव भवति अर्थावति एषणा वेगेन एतादृशानां कृते संसारकान्तारे ज्ञान अनुष्ठानादिष्वपि विकलता व्रतादिकं करोति इति भवति कुर्वन्नेव भवति एषणा वेगेन व्रतभङ्गः भवति कथं भङ्गः अनुष्ठाने वैकल्यं विकलता ज्ञानानुष्ठानादिषु विकलता भवति एषणा वेगेन तदानीं नरकमभिगच्छन्त्येव अतः अत्र ब्रह्मज्ञानवैधुर्ये सुकृतः स्वर्गादिलोकः न प्रोक्तः अपि तु निलयपातः प्रोक्तः स्फटम् ब्रह्मज्ञानं नास्ति चेत् कथं वा निलयपातः चेत् एतदर्थं ब्रह्मज्ञानं नास्ति चेत् एतस्य अनुष्ठानादिष्वपि पूर्णरूपेण दोषः समायाति दोषसम्भवः वर्तते तदानीं तु साक्षात् निलयपातः एव अतः ब्रह्मज्ञाने सति एतादृशपातनं न भवति सर्वत्रापि परमपुरुषमेव अवलोकयति वित्तेषणादिकमेव न भवति एषणात्रयमेव न भवति अतः स्वार्थं कार्यं न करोति यदा स्वार्थं न कार्यं न करोति तर्हि नरकं नाभिगच्छति यथा मन्दाकिन्या अपि वियत् तलात् प्रच्युतायाः निम्नगास्वभाव्यात् अवर्जनीयः क्षीरसागरसमावेशः क्रमशः तद्वदेव आत्मज्ञानविधुराणाम् एषणा वेगयोगेन ज्ञानानुष्ठानादि वैपरीत्यसम्भवेन अवर्जनीयो निरपातः निरपातः इति भावः मन्दाकिनी गङ्गा वियत्तलात् प्रच्युता स्वर्गात् वियत् नाम स्वर्गः स्वर्गतलात् प्रच्युता सा निम्नगा अधस्तादेव समायाति अतः क्षीरसागरलोकपर्यन्तं तु गच्छत्येव स्वर्गात् बहिर्निष्क्रान्ता सा क्षीरसागरं न गच्छति वा गच्छत्येव यतोहि निम्नगा सा निम्नगा इति निम्नगतिस्वभावा इत्यर्थः निम्नमा निम्नगाद्य निम्नगतियुक्ता निम्नगतिः स्वभावः जलस्य अतः क्षीरसागरपर्यन्तं तु गच्छन्त्येव क्रमशः एवम् आत्मज्ञानविधुराः एते आत्मज्ञानविधुराः कर्मानुष्ठाननिष्ठापठिष्ठाः यद्यपि एते आत्मज्ञानविधुराः कर्मानुष्ठाननिष्ठापठिष्ठाः परन्तु एषणा वेगः भवति चेत् एषणायाः वेगः भवति चेत् निलयपातः नरकपातः अवर्जनीयः भवत्येव एतादृशं कदाचिदपि न भवेत् इति कृत्वा एव एतादृशं कथनं किमिति कथनम् तदर्थमेव अत्र एके चात्मघनो आत्मघनो जनाः निरयपादम् अनुभवन्ति अतः एतस्मिन् जन्मनि एव इदानीमेव आत्मज्ञानं तत्तादृशम् अवाप्तव्यं तदनुगुणमेव उपासनादिकम् अनिवार्यम् इदानीमेव तदारब्धव्यम् इत्यर्थः यद्वा लोक्यते लोक्यन्ते अनुभूयन्ते इति लोकाः कर्मफलरूपाः योनयः लोकाः ऋजज्जनाः लोकस्तु भुवने जने च
के कर्म फल रूपा योनयः यदे तिर्य स्थावर जंगम इत्यादि रूपेण विद्यमानाः योनयः तेज असुर्याः आत्मज्ञान विधुराः असुर्याः आत्मज्ञान विधुराः एव असुराः तेषाम् उपभोग्याः असुरैः उपभोग्याः असुर्याः के असुर्याः आत्मज्ञान विधुराः राक्षसाः तामसाः विषये एव भवन्ति ते विषये एव भवन्ति किमर्थम् इति चेत् आत्मज्ञानं नास्ति लोकेपि ये परम् अधिकरूपेण विषयभोगलालसाः ते परमपुरुषमेव न जानन्ति इत्यर्थः स्पष्टरूपेण आत्मज्ञानं वर्तते चेत् ते तादृशेषु न प्रवृत्ताः भवन्ति प्रवृत्ताः वर्तन्ते अतः आत्मज्ञानविषये स्थैर्यं नास्ति इति ज्ञायते अतः आत्मज्ञानविधुराः असुराः तेषाम् उपभोग्याः असुर्याः लोकाः योनयः ते एव असुर्याः असुर्याः लोकाः इत्यर्थः असुर्याः लोकाः असुर्याः योनयः इत्यर्थः यस्मिंस्तमसि नात्मापि लक्ष्यते तदन्धन्तमः अन्धन्तमः अन्धन्तमः इति चेत् सः तादृशः तमः तस्मिन् स्वात्मानमपि स्वयं न द्रष्टुं शक्नोति यद्यपि आत्मदर्शनस्य कृते प्रकाशस्य आवश्यकता नास्ति अन्धं गाढान्धन्तमः इति चेत् आत्मानमपि न सः कथमपि परिचये प्राप्तुं न अर्हति परिचये प्राप्तुं कथमपि न अर्हति दूसरे को देखने के लिए आंख का जरूरत है इंद्रियों का जरूरत है या अपने को देखने के लिए तो इंद्रियों का जरूरत नहीं स्वयं देख पाएगा ऐसा भी स्थिति नहीं है अंधतमसी स्वात्मानमपि न पश्यति एतादृशी स्थितिः यस्मिन् तमसि न आत्मापि लक्ष्यते तदन्धन्तमः तच्च आत्मस्वरूप अज्ञानम् आत्मस्वरूपस्य अज्ञानम् देवोऽहं मनुष्योऽहम् इति भावः अहं कः मनुष्यः एवमेव लोके अस्ति भवान् कः मयि तु माणस्थो कवर्णसि तमने योग्येन मनुष्योऽहम् वस्तुतः मनुष्यो वा मनुष्यस्तु एषः देहः पाञ्चभौतिकः देहः देहात् व्यतिरिक्तः सः खलु सः पाञ्चभौतिकं देहमेव आत्मानं मनुते अतः गाढान्दन्तमः विना अन्यत् किमस्ति देवोऽहं मनुष्योऽहम् इति विपरीतज्ञानं तेन आविष्टाश्च तादृशानि नानाविधजन्मानि अभिगच्छन्ति तेन आविष्टाश्च तदेव विपरीतज्ञानं स्वाम् इदं स्वां मनुते इदं पाञ्चभौतिकदेहमेव देहमेव स्वां मनुते आत्मानं मनुते तदानीं किं भवति इति चेत् एतादृशज्ञानेन एतादृशं ज्ञानं विपरीतज्ञानं विपरीतज्ञानेन अनेन आविष्टाः तादृशानि नानाविधान्येव विभिन्नानि जन्मानि अभिगच्छन्ति इत्यर्थः जन्मपरम्परामेव प्राप्नोति अतः एतादृशे उपासने वेगः अपेक्षितः शीघ्रता अपेक्षिता झटित्येव उपासने अवतरितो भवेत् इत्यर्थः असुर्यानामते लोका अन्धे न तमसा मृताः तागश्च
गच्छन्ति ये